ஸ்ரீமதே ராமானுஜாய நமஹ. ஸ்ரீமதே நிகமாந்த மகாதேசிகாய நமஹ. ஸ்ரீ ரங்கநாத பாதுகா சஹஸ்ரம் பகு ரத்ன பத்ததிஹி ஷோடசி. முகபாகுர் உபாதேभ्यो वर्णान् सृष्टवतः प्रभोः प्रभत्ते पादुकां रत्नैर्व्यक्तवर्णव्यवस्थितिम्। मुखबाहुरुपादेभ्यो वर्णान् सृष्टवतः प्रभोः प्रभत्ते पादुकां रत्नैर्व्यक्तवर्णव्यवस्थितिम्। मणिविप्सितरक्तपीतकृष्णैर्भवती काञ्चन पादुके विचित्रा। युगभेदविकल्पितं मुरारेः युगपद्दर्शयतीव वर्णभेदम्। नवरत्नविचित्रिता मुरारेः पदयोस्त्वं मणिपादुके विभासि। नवकण्डवतीव सुन्दरेव प्रणयाज्जन्मभुवं समाश्रयन्ती। सहसा विनिवेद्य सापराधान् त्वदधीनस्वपदे मुकुन्दपादे। अरुणोपलसक्तमौक्तिकश्रीः स्मयमानेव विभासि पादुके त्वं। बहुरत्नसमुद्भवं मयूखं तव मन्ये मणिपादुके मुरारेः। चरणोपगतं मयूरपिञ्जं मकुटारोहणसाहसं प्रमाष्टुं। प्रभया हरिनीलमौक्तिकानां विकसन्त्या दिशसीव पादुके त्वं। मधुविच्चरणारविन्दलक्ष्म्याः स्रजमिन्दीवरपुण्डरीकपद्मां। तव माधव पादुके मणीनां प्रभया देवि सितासितारुणानां। वहते गिरिशस्य मौलिगङ्गा कुमुदेन्दीवरपद्मकाननानि। पृथग्विधानां द्युतिभिर्मणीनां त्वां पादुके लोहितशुक्लकृष्णां। विहारहेतोरिह रङ्गभर्तुः पादानुषक्तां प्रकृतिं प्रतीमः। कमालनीलद्युतिमिन्द्रनीलैर्मुक्तानुविद्धां मणिपादुके त्वाम्। अवैमि रङ्गेश्वर कान्तिसिन्धोर् वेलाम् अविश्रान्त गतागतार्हाम्। अवैमि रङ्गेश्वर पादुकाभ्याम् अकालकाल्यं विभवं विधातुं। वज्रेन्द्र नील व्यपदेशदृश्यं बन्दीकृतं नूनमहस्त्रियामं। पदस्य गोप्त्री भवती मुरारेर्मणिस्पृशा मौक्तिकरत्नभासाम्। अन्तर्दृशां साञ्जनया मुनीनाम् अनत्तिकर्पूरशलाकयेव। मुक्तामयूखप्रकरैः सुभद्रा कृष्णा महेन्द्रोपलरश्मिजालैः। मान्या मुरारेर्मणिपादुके त्वं विहारयुक्ता विजयं वृणोषि। विचित्रवर्णा मणिपादुके त्वां छन्दोमयीं सामनिबद्धगीतिं। मुनीन्द्रजुष्टां द्विपदां मुरारेः प्रत्यायिकां काञ्चिदृचं प्रतीमः। प्रसेदुषी गोत्रपितप्रणामैः पुष्णासि रङ्गेश्वर पादुके त्वं। मणिप्रभा प्रदेशात् प्रायस्तदर्हानि शरासनानि। शोनाश्मनां तव हरिन्मणिरश्मिभिन्नं बालातपं बलिविमर्दनपादरक्षे। श्यामीकृतं शुकशकुन्तगणप्रवेशात् शङ्के सतां किमपि शालिवनं विपक्वम्। संविद्यमानमणिविद्रुममौक्तिकश्रीः सैरन्ध्रिकेव भवती मणिपादरक्षे। प्रस्तौति रङ्गनृपतेश्चरणारविन्दे कस्तूरिकागुसृणचन्दनपङ्कचर्चाम्। आतन्वतीम् असुरमर्दनपादरक्षे शुद्धान्तपक्ष्मलदृशां मदनेन्द्रजालं वैहारिकीं विविधरत्नमयूखलक्षात् मन्ये समुद्वहसि मोहनपिञ्चिकां त्वं रत्नैर्व्यवस्थितसितासितशोनवर्णैः आलोकवद्भिरजहत् श्रुतिसन्निकर्षैः द्रष्टुं मुकुन्द चरणावनिमेषदृश्यौ सन्दृश्यसे जननि संवृतनेत्रपङ्क्तिः गारुत्मतान्त ऋतमौक्तिकपङ्क्तिलक्ष्यात् दुर्वामधूकरर्चितं दुरितोपशान्त्यै मातस्वयं वहसि मुग्धधियां प्रजानां मङ्गल्यमाल्यमिव माधव पादुके त्वं रङ्गाधिराजपदरक्षिणि व्राजते ते वज्रोपसङ्घटितमौक्तिकविद्रुमश्रीः सक्ता चिरं मनसि संयमिनां निवासात् सूर्येन्दुवह्निमयमण्डलवासनेव आसक्तवासवशिला शकला स्वदीयाः पद्मासहाय पदरक्षिणि पद्मरागाः प्रत्यक्षयन्ति कमपि भ्रमराभिलीनं पादारविन्दमकरन्दरसप्रवाहम् अन्तःपुराणि समयेषु अभिगन्तुमेका रङ्गेशितुर्ज्ञपयसीव पदावनि त्वं मुक्तांशुजालमिलनाद्रुचिरैः प्रबालैः बिम्बाधरं स्मितविशेषयुतं प्रियाणां रङ्गेश्वरस्य मृगयोश्चरणावसक्तां रक्षकपीन्द्रमकुटेषु निवेशयोग्यां मन्ये पदावनि निबद्धविचित्ररसां मायामृगस्य रचिताम् इव चर्मणा त्वां बध्नासि रङ्गपति विभ्रमपादुके त्वं माया किरातमकुटे नवबर्कमालाम् आकृष्टवासवधनुःशकलैर्मणीनाम् अन्योन्यसङ्घटित कर्बुरितैर्मयूखैः अन्योन्य बन्धुरहरिन्मणिपद्मरागा रङ्गेश्वरस्य चरणावनिराजसे त्वम् आत्मोपमान विभवा चरितार्थयन्ति शैलात्मजा गिरिशयोरिव मूर्तिमेकां तापत्रय प्रशमनाय समाश्रितानां सन्दर्शितारुणसितासितरत्नपङ्क्तिः पुष्णासि रङ्गनृपतेर्मणिपादुके त्वं प्रायः सरोजकुमुदोत्पलकाननानि देहद्युतिं प्रकटयन्ति महेन्द्रनीलाः शौरे पदाम्बुजरुचिं तव पद्मरागाः अन्योन्यलब्धपरपागतया त्वमीशाम् आभाति कान्तिरपरां मणिपादरक्षे आकीर्णमौक्तिकहरिन्मणिपद्मरागाम् अम्बोजलोचनपदावनि भावये त्वां तत्पादविश्रमजुषां श्रुतिसुन्दरीणां वर्णोपधानमिव मौलिनिवेशयोग्यम् आसन्नवासवशिलाशकलास्त्वदीयाः पद्मेक्षणस्य पदरक्षिणि पद्मरागाः सम्भावयन्ति समये क्वचित् उष्णभानोः सद्यः प्रसूत यमुना सुभगामवस्थाम् मुक्तेन्द्रनीलमणिभिर्विहिते भवत्याः पङ्क्ति दृढे परमपूरुषपादरक्षे मन्ये समाश्रितजनस्य तवानुभावात् उन्मोचिते सुकृतदुष्कृतशृङ्गले द्वे उद्गीर्णगाढतमसो हरिनीलभङ्गाः ताराविशेषरुचिराणि च मौक्तिकानि त्वत्सङ्गमात् सरसिजेक्षणपादरक्षे। संयोजयन्ति दिशया भव मौलिचन्द्रम्। विष्णोपदेन घटिता मणिपादुके त्वं व्यक्तेन्द्रनीलरुचिरुज्ज्वल मौक्तिकश्रीः। कालेषु दीव्यसि मरुद्भिरुदीर्यमाना कादम्बिनीव परितस्फुटवारिबिन्दुः। भासा स्वया भगवतो मणिपादरक्षे मुक्तान्वितामरतकोपलपद्धतिस्ते। नित्यावगाहनसहं सकलस्य जन्तोः गङ्गान्वितं जनयतीव समुद्रमन्यम्। सूर्यात्मजा हरिशिलामणिपङ्क्तिलक्ष्यात् त्वां नित्यमाश्रितवती मणिपादरक्षे। आदौ जनार्दनपदेशनमात्रलग्नाम् आसन्नमौक्तिकरुचा हसतीव गङ्गाम्। पर्यन्तसङ्घटितभासुरपद्मरागाः पद्मोदरभ्रमरकान्ति मुषस्त्वदीयाः। त्वत्संश्रयेण चरणावनिशक्रनीलाः पीताम्बरेण पुरुषेण तुलां लभन्ते। शङ्गे पदावनि सदा परिचिन्वती त्वं रङ्गेषु दुश्चरणपङ्कजसौकुमार्यम्। अग्रे महोभिररुणोपलमौक्तिकानां प्राज्यां विनिक्षिपसि पल्लवपुष्पपङ्क्तिं। निर्गच्छता चरणरक्षिणि नीयमाना रङ्गेश्वरेण भवति रणदीक्षितेन। सूते सुरारिसुभटी नयनाम्बुजानां ज्योत्स्नीं दिशामिव सितासितरत्नभासा। मरतकहरिताङ्गी मेदुरा पद्मरागैः अभिनवजलबिन्दु त्यक्तमुक्ताफलश्रीः। कलयसि पदरक्षे कृष्णमेघप्रचारान् कनकसरिदनूपे शाद्वलं सेन्द्र कोपम्। विरचितसुरसिन्धु विष्णुपादारविन्दात् समधिकमनुभावं पादुके दर्शयन्ती। बलभिदुफलमुक्ता पद्मरागप्रकाशैः परिणमयसि नूनं प्राप्तशोणं प्रयागम्। विविधमणिमयूखैर्व्यक्तपक्षां विचित्रैः जलनिधिदुहितुस्त्वां वेद्मिलीलाचकोरीम्। अनिशम् अविकलानां पादुके रङ्गभर्तुः चरणनकमनीनां चन्द्रिकाम् आपिबन्ति। चरणकमलसेवा सङ्गिनां रङ्गभर्तुः विनयगरिमभाजां वर्जितैरातपत्रैः। पुनरपि पदरक्षे पुष्यसि त्वं सुराणां बहुविधमणिकन्त्या कान्त्या बर्हि पिञ्चातपत्रम्। मरतकरुचिपत्रा मौक्तिकस्मेरपुष्पा स्फुटकिसलयशोभा भासुरै पद्मरागैः। फलमखिलमुदारा रङ्गनाथस्य पादे कलयसि भवतीन कल्पवल्लीव काचित्। बहुमणिरुचिराङ्गीं रङ्गनाथस्य पादात् निजशिरसि गिरीशो निक्षिपन् पादुके त्वां। स्मरति ललितमन्तर्लालनीयं भवान्त्याः तरलगणकलापं षण्मुखस्यौपवाह्यम्। विविधमणिसमुद्यै व्यक्तमापादयन्तीं दिवसरजनिसन्ध्या यौगपद्यं मयूखैः। उपनिषदुपगीतां पादुके रङ्गिणस्त्वाम् अघटितघटनार्हां शक्तिमालोचयामः। सकलमिदमवन्त्ये शासने स्थापयन्ति मुरमदनपदस्था मौक्तिकादिप्रकार्या। प्रकटयसि विशुद्ध श्यामरक्तादिरूपान् फलपरिणति भेदान् प्राणिनां पादुके त्वं प्रदिशति मुदमक्ष्णोः पादुके देहभाजां शतमहमणिपङ्क्तिः शार्दिनस्तुल्यवर्णा परिसरनिहितैस्ते पद्मरागप्रदीपैः घनतरपरिणद्धा कज्जलश्यामिकेव कलयापि हानिहरहितेषु सदा तव मौक्तिकेषु परितप्रतते उपरज्यमान हरिणाङ्कतुला हरिपादुके हरिशिलामहसा मरदकपत्रला रुचिरविद्रुमपल्लविता ऋतुरमौक्तिकस्तभकिता निगमैः सुरभिः उपवनदेवदेव चरणावनिरङ्गपदे अभिलषतो विहारमभिगम्य पदं स्पृशसि सदोत्तुङ्गे रङ्गक्षितिरमणपादप्रणयिनि त्वदालोके तत्तन्मणिकिरण संवेदकलुषे प्रतिस्रोतो वृत्त्या प्रतितरुचिभेदं न सहते नवाम्बस्वाच्छन्द्यं रमदमरकोटीर मकरः जनयसि पदावनि त्वं मुक्ताशोनमणिशक्रनीलरुचा नखरुचि सन्तति रुचिरां नन्दक निस्त्रिंस सम्पदं शौरेः जनयसि पदावनि त्वं मुक्ताशोन मणिशक्रनीलरुचा नखरुचि सन्तति रुचिरां नन्दक निस्त्रिंस सम्पदं शौरेः। इति श्रीरङ्गनाथ पादुका सहस्रे बहुरत्न पद्धतिः षोडशी।